ராம ராம ஜெய ராஜா ராம், ராம ராம ஜெய சீதாராம், ராம ராம ஜெய ராஜா ராம், ராம ராம ஜெய சீதாராம். ஸ்ரீமத் வால்மீகி ராமாயணம் Sundarakaanda Parayanam 37th Sargam. Here Hanuman shows the Vishwarupa Darshana to Sita Devi. The sage Valmiki explaining in the 66 slokams here, all are requested to pray for yourself and your family and for all, including for the universe people. Sabdadrimshah Shargah Hanumata Vishwarupa Darshanam Sita Chavasanam Shudva Purnachandra Nibanana Hanumantamuvashetam Dharmartha Sahitam Vachaha Amrutam Vishya Samrishtam Dvaya Vanarabashitam Yachanan Yamana Ramo Yacha Soha Parayanaga Aishwarye Vasuvastirne Vyasane Vasutharune Rajvela Purusham Batva Kritanda Parikarshati Vitirno Namasahmasarchya Praninam Plavagotamaha Saumitri Mamsa Ramamsa Vyasanaihi Pachyamohitan Sogasyasya Gataparam Ragavo Adhikamishyatihi Plavamana Parishanto Hatanau Shagare Yata Rachasanam Kshayam Kritva Sidayitva Charavanam Lankamun Movitam Kritva Gata Drashyati Mampadihi Chavashyah Sandravarasveti Yavadevana Puryate Ayam Samvatsaraha Kalastavadhi Mama Jivitam Vardade Dasamo Maso Dhautu Seshau Plavankamaha Ravanena Nisamsena Samayoya Kruto Mamaha Vibhishanena Chaprardra Mama Niryadhanam Pratihi Anunidaha Pratyena Nachadad Gurute Matim Iti Sanjitya Hanumamstata Plavaga Saddhamaha Dashyamasa Vaidehya Swamrupa Mahirdanaha Mama Pradipratanam Hi Ravanashya Rochate Ravanam Margade Sankhe Mrudyuho Kalavacham Ghatam Jeshta Kanya Anala Nama Vibhishana Suthakabe Dhayama Meta Maghyata Matra Prahitaya Swayam Asam Seyam Harisreshta Shipram Mam Prashyate Patihi Andaratma Hime Suddhas Dasmimsa Bhagavo Gunaha Utsaha Baurusham Santlaman Rusamashyam Kritanjataha Vikramanja Prabhavacha Santivanara Ragave Chadurdasha Sahasrani Rakshasanam Jhakanayaka Janastane Vina Bratra Shatruhu Kastasya Nodvijet
न शक्यस्तु वलयितुं व्यसनैः पुरुषर्षभः अहं दश्य प्रपावञ्च शक्रस्येव भुडोमजा सरजालां सुमाञ्चूरः कबेरामदिवाकरः शत्रुरक्षोमयं दोयमुपशोषं नयिष्यति इति सञ्चल्पमानं धाम रामार्ते शोकगर्जिता अश्रुसम्पूर्णनयनामुवाच वशनं कविः श्रुत्वैव तु वशो मह्यं क्षिप्रमेष्यति राघवः समुं प्रकर्षन् महती हरिर्ष घनशङ्कुला अथवा मोसयिष्यामि द्वामद्यैव हि रावणात् अस्माद् कादुबारोह मम पृष्ठमनिन्दिते द्वां पृष्ठगतां कृत्वा सन्दरिष्यामि सागरं शक्तिरस्ति हि मे लोढुं लङ्कामभिशरावणाम् अहं प्रश्रवणस्थाय राघवायाध्यमैथिलिः प्रापयिष्यामि चक्राय हव्यं हुतमिवानवः त्रस्यै यद्वैदेही राघवं सहलक्षणं व्यवसाय समायुग्धं विष्णुं दैत्यवते यत् द्वद्दर्शनकृतोत्साहमाश्रमस्तं महाबलं पुरन्दरमिवासीनं नागराजस्य मूर्धनि पृष्ठमारोह मे देवी मा विकङ्क्षास्व शोभने योकमन्विच्छ रामेण ससाङ्घनेव रोहिणी गदयन्तीव चन्द्रेण सङ्गमिष्यसि रोहिणी मद्पृष्ठपतिरोहध्वं तराकशे महार्णवम् न हि मे सम्प्रयादश्यध्वामितो नयतो अङ्घनेः अणुकन्थं गतिं शब्दाः सर्वे लङ्कानिवासिनः यतैवाहमिह प्राप्तस्तयदैवाहमसंशयं यास्यामि पश्य वैदेही द्वामुद्यम्य विहायसम् मैथिलीदु हरिश्रेष्ठा श्रुत्वा वसनमुद्धमं हर्षविस्मितशर्वाङ्गी हनुमन्दमदा प्रविद हनुमन्धूरमध्वानं गतं मां वोढुमिच्छसि तथैव गलुते मन्ये कवित्वं हरियूदभः गतं वा अल्पशरीरस्त्वं मामितो नेतुमिच्छसि सकाशं मानवेन्द्रस्य बर्दुर्मे प्लवकर्षभः सीताया वशनं श्रुत्वा हनुमान् मारुतात्मजः चिन्तयामास लक्ष्मीवान्नवं परिभवं कृतं न मे जानाति शक्त्वं वा प्रभावं वा असिदेशनाः तस्माद् पश्यति वैदेही यत्रूपं मम कामदः इति सञ्जित्य हनुमां सदा प्लवगसद्धमः दश्यमासा वैदेह्या स्वं रूपमहिमर्दनः तस्माद् पादपाद्दिमानुप्लव्य प्लवगर्षभः ततो वर्धिपुमाराभे सीता प्रत्ययकारणात् मेरुमन्दरसङ्गासो बभौ तीब्धानलप्रभः अक्रदे व्यवस्थे सीताया वानरोत्तमः हरिः पर्वतसङ्गादहस्ताम्रो वग्द्रमहाबलः वज्रदं श्रखनो भीमो वैदेहीमिदमब्रवीत् सबर्बदवनोद्देशा
साट्टप्राहारतोरणां लङ्कामिवां शनाधां वा नयितुं शक्तिरस्तु मे तदवष्टाभ्यदां पुत्तिरवं देवी विकाङ्क्षयाः विचोकं गुरुवैदेही राघवं सखलक्षणम् तं दृष्ट्वा चलशङ्कासमुवाच जनकात्मजाः पद्मपत्रविशालाक्षी मारुदश्यौरसं सुदम् दवशद्वं बलं शैव विजानानि महाकवे वायोरिव गतिं शापि तेजश्चाग्नेरिवाद्भुतम् प्राकृतो अन्यगतं क्षेमां भूमिका गन्तुमर्हति उद्देरप्रमेयस्य भारं वानरभुङ्गवः जानामि गमने शक्तिं नयने शाभिते ममः अवश्यं सम्प्रदार्य आसु कार्यसिद्धिर्महात्मनः अयुक्तं तु सुविश्रेष्ठ मम गन्तुं द्वयासगः वायुवेगसवेगस्य वेको मां मोहयेदवः अहमागशपापन्ना हयुबर्युबरिशाघरं प्रपदेयं हि ते पृष्ठात् भयाद्वेखेण कच्चदक पतिता सागरे साहं दिमिनग्रज्जशाकुले भवेयमासु विवशा यादशामन्नमुत्तमं न च सस्येद्वयाशार्धं गन्तुं शत्रुविनाशनः कलत्रवधि सन्देह स्वद्भिव्यानसंशयः क्रियमाणं तु मां दृष्ट्वा राक्षसा भीमविक्रमाः अनुकच्छेयूरादिष्टा रावणेन दुरात्मना दैस्त्वं परिव्रतशूरैः शूलमुद्गरवाणिभिः भवेस्त्वं संशयं ब्राद्धो मया वीरगणत्रवान् सायुधो बहवो व्योम्नि राक्षसास्त्वं निरायुधः गदं शक्ष्यसि संयोद्धुं मां शैव परिरक्षितुम् युद्धमानस्य रक्षोभिस्तवदै क्रूरकर्मभिः प्रूपदेयं हि ते पृष्ठात् भयार्दागविषद्दमः अदरक्षांसि भीमानि महान्ति बलवन्ति च कथञ्चित् साम्भराये ध्वां जयेयुगविषत्तमः अथवा युध्यमानस्य वदेयं विमुखश्यते बदितां च गृहीत्वा मां नयेयुपावराक्षसाः मां वा हरेयुर्द्वन्द्वस्ताद् विशचेयुर्दापि वा अव्यवस्थौ हि दृश्यते युद्धे जयपराजयो अहं वा अभिविद्येयं रक्षोभिरभिदर्जिताः द्वत्प्रपद्येतो हरिश्रेष्ठ भवे निष्फल एव तुः कामं त्वमसि प्राप्तो निहन्तुं सर्वराक्षसान् राघवस्य यचोषीवान् यदा सन्दुराक्षसैः अथवा आदाय रक्षांसि नियसेयु संहृदेहि मां यत्र ते नाभिजानीयुर्हरयो नाभिराघवौ प्रयत्नस्तु मदर्दो अयं ततस्तव निधर्मृगः त्वया हि शहरामस्य महानाकमणे कुणाः मयि जीवितमायद्धं राघवस्य महात्मनः प्राद्रूणां च महाबाहो दद्रराजकुलस्य च दौनिराशौ मधुर्दं तु शोकछन्दाभिगर्जितौ सहस्रवर्ष हरिभिस्द्रक्ष्यत प्राणसङ्ग्रहं भर्तृभक्तिं पुरस्कृत्य रामधन्यस्य वानरः न भृश्यामि शरीरं तु पुंसो वानरपुङ्गवः
न स्वपृशामि शरीरं दुबुषो वानरभुङ्गवः न शबृशामि शरीरं दुबुंशो वानरभुङ्गवः नाहं सम्भृशं स्वतो खात्रं मिच्छेयं वानरोत्तमः यदहं कात्रसम्भृशं रावणस्य बलात्कताः अनीचा किं करिष्यामि विनाता विवचासतीः यति रामो दशग्रीवमिह अद्वासबान्धवं मामितो गृध्य गच्छेद दद्दश्य शत्रुसम्भवेत् श्रुदा हि तिष्ठच्च मया पराक्रमा महात्मनस्तस्य ரணாவமர்दिनः नद्धेव गन्धर्व भुजङ्गराक्षसा भवन्ति रामेण सामाही संयुगे समीष्यदं संयदि चित्रकार्मुकं महाबलं वाशवतुल्यविग्रमं सलक्ष्मणं गोविषहेतराघवं सुताचुनं धीभ्रमिवानिलेरितं सलक्ष्मणं राघवमाझिमर्दनं दिशानिजं मन्दमिव मेस्तिदं सहेदगो वानरमुग्यशंयुगे युकान्दशूर्यप्रतिमं शरार्चिषं समे हरिश्रेष्ठः सलक्ष्मणं बदिं सयूदभं क्षिप्रमुखोदबादयः शिराय रामं प्रदिशो गगर्षिता कुरुष्व मां वानरमुख्य हर्षिता इति श्रीमद् रामायणे सुन्दरकाण्डे सप्तत्रिंशः सर्गः. Thus, in this Srimad Valmiki Ramayanam, the sage Valmiki explaining about this Sundarakanda Parayanam, in this 37th Sargam, the Hanuman's Vishwarubha, you might be hear the voice when the Sloham chants by Janardana. Here, all some 120 musical instruments was, you might be heard this sound. That is, Hanuman shows the Vishwarupa Darshana. The effect of this Vishwarupa Darshana is only Nasprushami Shariram Dhu Bumsho Vanara Bungavaha Nasprushami Shariram Dhu Bumsho Vanara Bungavaha Nasprushami Shariram Dhu Bumsho Vanara Bungavaha. This Srimad Valmiki Ramayana Sundarakanda Parayana completes 37th Sargam. Next, we can hear 38th Sargam. Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram, Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram. Jai Bol Anjaneya Swami ki Jai.